हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतमस्ति। सर्वेभ्यः नमः। वयं श्रीमदरविन्दस्य जीवनचरितम् अथवा तस्य साधना तस्य विषये वयं प्रतिसप्ताहे यत्किञ्चित् पश्यन्तः स्मः। अग्रे यदि गच्छामः किञ्चित् पूर्वमुक्तं प्रस्तावनं कृत्वा केचन महापुरुषाः तं मिलितवन्तः। तेषां महापुरुषाणाम् अनुभूतिः का इति विषये अद्य आरभ्य किञ्चित् ज्ञातुं प्रयत्नं कुर्मः। इत्युक्ते केचन साक्षात् मिलित्वा वार्तालापं कृतवन्तः, केचन मिलित्वा आगत्य स्वानुभवम् अनुभूतिं च प्रकटीकृतवन्तः। तत् किमिति अद्य द्रष्टुं प्रयत्नं कुर्मः। पूर्वमुक्तं किञ्चिदिव स्पर्शनं यदि कर्तुं गच्छामः तर्हि अस्माकं मनसि एव भिन्नाः स्तराः सन्ति। तदेव उन्नतमनः, दीप्तमनः, बोधिमनः, अधिमनः इति वयं पठितवन्तः। इत्युक्ते हयर् मैंड, इल्युमैन्ड मैंड, इंट्यूटिव मैंड एंड ओवर मैंड इति। तावता न तदग्रे अस्ति अतिमानसम् इति। अतिमानस मनः इति अथवा अतिमानसम् इति सूपर् मैंड इति। तत् नागतं कृष्णस्य आगमनेन अधिमानसः इति यत् वयम् ओवर् मैंड इति यत् वयं वदामः तत् तस्मिन् आगतमस्ति। कृष्णः अत्र मानवः एव जन्म प्राप्तवान्। तस्मिन् यदस्ति तत् यत्किञ्चित् भूमिम् आगन्तुं प्रयत्नं तत्र कृतवती, इत्युक्ते सा शक्तिः कृतवती इति यदि चिन्तयामः, तं तपः कृत्वा इतोपि भौतिकशरीरं, मानवशरीरम् आनीतवान् श्रीमदरविन्दः इति। तस्मिन् प्रविष्टः श्रीकृष्णः एतत् 26तमे वर्षे अभवत्, 1926 मध्ये। तस्य अनन्तरं श्रीमदरविन्दः 50 पर्यन्तं 1950 पर्यन्तं भूमौ तया शक्त्या सह स्थितवान् अस्ति। अनन्तरम् इतोपि सम्पादितं तां शक्तिं सर्वमपि श्रीमातरं प्रेषितवान् इति अग्रे वयं तद्विषये चिन्तयामः। तर्हि भूमौ अथवा पृथिव्यां भौतिकस्तरे अधिमानसः तु तत्र साधितः अस्ति इति यदि चिन्तयामः, इत्युक्ते अतिमानसस्य अवतरणाय मार्गः तत्र स्थापितः अस्ति इति। अत्र विशेषप्रयत्नेन अतिमानसमपि आनेतुं शक्नोति मानवः इति। तत् कथं भवति, तदा किं भवति इति यद्यपि अग्रे पश्यामः। तर्हि यदा एतद् आनयनानन्तरं वयं पूर्वमपि चिन्तितवन्तः, तपः करणे श्रीमदरविन्दः तस्य शरीरच्छाया कथमासीत्, सः महोदयः तस्य व्यवहारः, विचारः इत्यादिकं कथमासीत् इति विषये भक्ताः किञ्चित् प्रकटितवन्तः इति वयं पूर्वं किञ्चित् पठितवन्तः। किन्तु सर्वदा वयं तु जानीमः एतत् लोके किं वदन्त्यः तु बहु भवन्ति, रूमर्स् इति वदामः किल। तदा राजकीयजीवने स्थातुम् अशक्तः तत्र श्रीमदरविन्दः इतः गतवान् इति एका तत्र वार्ता इव प्रसृता सर्वत्र अस्ति। तेन वस्तुतः रवीन्द्रनाथ ठाकुर इति यः
शान्तिनिकेतन स्थापकः इत्यादिकं वयं जानीमः, आध्यात्मिकप्रवक्ता इति प्रायः वक्तुं शक्नुमः। तं यदि परिशीलयामः, सः महोदयः अपि एतादृश्यः किंवदन्त्यः श्रुत्वा खिन्नः अभवत् इति। सः रवीन्द्रनाथः श्रीमदरविन्दं मिलितवान् किल तत्र, तर्हि तस्य 1927 वर्षे गुरुदेवः रवीन्द्रनाथः पुदुच्चेरीं गत्वा श्रीमदरविन्दं दृष्टवान्। तेन सह साक्षात्कारस्य पश्चात् रवीन्द्रनाथः इत्थं वदति स्म। अत्र वस्तुतः वदन्ति आरम्भे एव, हे अरविन्द मम प्रणामान् स्वीकरोतु इति। सः रवीन्द्रनाथ ठाकुर श्रीमदरविन्दं दृष्ट्वा उक्तवान् इति। तस्य कथनं किम् आसीत् इति वयं किञ्चित् द्रष्टुं प्रयत्नं कुर्मः। इदानीं प्रथमदर्शने एव अरविन्दः आत्मतत्त्वम् अन्विष्य साधितवान् इति मया सुस्पष्टं ज्ञातम्। चिरकालं यावत्तु साधनं कृतवान् इत्यतः मौन गम्भीर शक्तिम् उद्दीपयन्तीं काञ्चित् विभूतिं श्रीमदरविन्दः सम्पादितवान्। विभूतिः अवतारः कश्चन दिव्य शरीरं दिव्यं सः सम्पादितवान्, साक्षात् भगवान् एव इति। अन्तरङ्गे प्रकाशमानं तेजः तस्य मुखमपि दीपयदस्ति। यदि अन्तः यत् दीपः ज्वलति तत् तस्य मुखे अपि तस्य प्रकाशः, सः प्रकाशः दृश्यते। इतोपि तदतिरिच्य आत्मशक्तिः इव, बहु शक्तिमान् इव सः दृश्यते। समस्तेन विश्वेन सह सम्बन्धं कल्पयित्वा मानवात्मना शान्तिं स्वातन्त्र्यं च सम्पादितुं मार्गं ऋषयः उपदिष्टवन्तः। ऋषयः अस्मान् किम् उपदेशं कृतवन्तः, किम् उपदिष्टवन्तः इत्युक्ते शान्तिम् अपि उपदिष्टवन्तः। तत्र स्वातन्त्र्यम् अपि, स्वातन्त्र्यम् इत्युक्ते कस्य स्वातन्त्र्यं? केवलं भौतिकम् इति न, आत्मनः तस्य ज्ञानसम्पादनमेव स्वातन्त्र्यम्। तं प्रबोधमेव श्रीमदरविन्दस्य वाक्। तत् ते ये ऋषयः अस्मान् प्रबोधितवन्तः, आत्मान् ज्ञातुं सूचितवन्तः। श्रीमदरविन्दस्य वाक् इत्युक्ते केवलं तेषां तत्र प्रबोधः एव। यत् ते उक्तवन्तः तदेव अस्माभिः आचरणीयम् इति। भौतिकं विषयं किमपि वदतु, एतत् सर्वमपि प्राचीनस्य ऋषिसम्बन्धः एव। तत्र ऋषिणः यत् उक्तवन्तः तत्सम्बन्धमेव इति सूचयति। तस्य वाक्येव तथा अस्ति इति अत्र श्रीमदरविन्दस्य दर्शने अहम् अनुभूतवान् इति तत्र रवीन्द्रनाथः वदति। तं प्रति मया उक्तं, भवतः मुखात् मन्त्रमयीं वाणीं श्रोतुम् उत्सहामहे। भवतः मन्त्रयुक्तवाण्या भारतदेशः सर्वः अपि विश्वं प्रबोधयितुं शक्नोति। अतः विश्वगुरुः इति भारतदेशः भवति भवेत् इति भवितुं समर्थः अस्ति, देशः समर्थः अस्ति इति वदन्ति। अतः एव देशम् एतत् ज्ञानं प्राप्य प्रपञ्चस्य कृते एतत् प्रसारयितुं भारतदेशः एव समर्थः। तत् मूलं भवान् एव, भवतः मुखात् आगच्छति चेत् देशः सिद्धः भवति। यदि देशः सिद्धः भवति तस्मात् विश्वं प्रति एतत् प्रबोधनं सर्वेभ्यः गच्छति।
तत्र अतः भवतः मन्त्रयुक्ता वाणी अपेक्षते इति। तत्र यदा वस्तुतः अरविन्दः तरुणः आसीत् तदा एव अरविन्दस्य वदनं दृष्ट्वा एव अहं चिन्तितवान् एषः प्रमुखः इत्युक्ते स्वातन्त्र्यसमरसमये अपि तदा यदा अरविन्दः आसीत् तदा अपि रवीन्द्रनाथ ठाकुर तत्र अरविन्दं दृष्टवान् इति। अतः तदा युवकं दृष्टवान्। अद्य परिणतप्रज्ञाभासुरां तस्य मूर्तिम् इत्युक्ते प्रकाशमान्तम् अस्ति तस्य मूर्तिः। प्रशान्तगम्भीरे परिसरे दृष्ट्वा मौनं मम भक्तिगीतम् आलापयामि इति। एतत् रवीन्द्रनाथ ठागोर् महोदयस्य वचनानि एतानि। अनेन अरविन्दः श्रीमदरविन्दः किं साधितवान्, अस्मान् कथं व्यवहर्तुं सूचितवान् इति इतोपि स्पष्टं ज्ञायते। साक्षात् श्रीकृष्णः एव तस्मिन् प्रविष्टवान्। ततः सः अत्र स्थित्वा तपसा सः महोदयः श्रीमदरविन्दः प्रत्यक्षं तस्य अनुयायिनी इति यदि वयं वदामः तया तस्य सहभागिनी इव तत्र आगता अन्या शक्तिः इति यत् वदामः श्रीमाता, सा प्रत्यक्षं प्रपञ्चे कथं व्यवहरणीयम् इति सूचयन्ती सापि अस्ति। द्वयमपि ज्ञात्वा अस्माभिः अग्रे गन्तव्यम् अस्ति। इतोपि सुस्पष्टम् अग्रे ज्ञातुं प्रयत्नं कुर्मः। जयतु जयतु संस्कृतं, जयतु जयतु भारतम्।